श्री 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 महालक्ष्मी महासरस्वती महाकाडे संपूर्ण अरुद्धहद्वाय विद्याश्तोत्र शदनवस्य तुमकुमारचनांग करिष्ये चलो प्रार्थना वाढ करी तुमकुमारचा सुरुवात ओम श्री महालक्ष्मी नमः नमः ॐ जयायै नमः ॐ सर्वागताय नमः ॐ महागौर्ये नमः ॐ वाराय नमः ॐ कमलप्रियाय नमः ॐ महासरस्वत्ये नमः ॐ कमलाय नमः ॐ मायायै नमः ॐ आतङ्गाय नमः ॐ अपराय नमः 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 ॐ ॐ शिवाय नमः ॐ कुण्डल्ये नमः ॐ वैष्णव्ये नमः ॐ क्रियाये नमः ॐ श्रियाय नमः ॐ इन्द्राय नमः ॐ गिरिशाय नमः ॐ सुबराय नमः ॐ अम्बिकाय नमः ॐ ताराय नमः ॐ पद्मावत्ये नमः हंसाये नमः ॐ पद्मनाभसहोदरे नमः ॐ ओमर्णाय नमः

ओम सर्वर्णा नम ओम हरप्रियाये नम ओम महालक्ष्मी नम सिद्धय नम ओम स्वादाए नम ओम स्वाहाये नम ऐसी ओं त्रिपन्ध्याय नम ओं त्रिपुरांतकाये नम ओं दृशक्ताये नम ईलाये नम ओम दुर्गाये नम ओम ब्राह्म्ये नम ओक्यवासि ய <laughs> நோம் <laughs> ॐ प्रधंसिन्ये नमः ॐ सलज्जाय नमः ॐ कुलज्ञाय नमः ॐ प्राज्ञं प्रभाय नमः ॐ सुन्दर्ये नमः ॐ वागेश्वर्ये नमः ॐ शलाक्षाय नमः ॐ सुमङ्गल्ये नमः ॐ काल्ये नमः ॐ माहेश्वरे नमः ॐ चड्याय नमः ॐ भैरव्ये नमः ॐ भुवनेश्वरे नमः ॐ निय नमः ॐ सानन्दविवाहाय नमः ಸತ್ಯಜ್ಞಾ ನಮಃ ನಮೋಪ ನಮಃ ಮಹೇಶ್ವರ ಪ್ರಿಯಂಕರ್ಯೇ ನಮಃ ಮಹಾತ್ರಿಪುರಸುಂದರ್ಯೆ ನಮಃ ದುರ್ಗಾಪರೇಶ್ವರೇ ನಮಃ ಅಂಿಕಾಶ್ವರಿಯ ನಮಃ ಚಂಡಿಮೇಶ್ವರೇ ನಮಃ ರಾಜ್ಯಮಂಗಳಿಣ್ಯೆ ನಮೋ ನಮಃಮಾಂಗಲ್ಯ್ಯೆ ಶಿವೆ ಸರ್ವಾರ್ಧ ಸಾಧಕೆ ಶರಣ್ಯ ತ್ರ್ಯಂಬಕೆ ಗೌರವೇ ನಾರಾಯಣೆ ನಮೋಸ್ತುತೆಮಂಗ ಮಾಂಗಲ್ಯ ಶಿವೆ ಸರ್ವಾರ್ಧ ಸಾಧಕೆ रण्येत्रे भवे नारायणी नमोऽस्तुते ॐ श्री श्री महालक्ष्मी नम सरस्वती नमः काली नमः विद्या कुङ्कुमा समर्पयामि पुष्पात् समर्पयामि अक्षदार्चनं समर्पयामि We हि धर्मस्य रा निर्भवति भारत अभ्युस्ता धर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्म सम्भवामि युगे युगे हर नमः पार्वती पतये हर

Hare